अथात्मानगुम् शिवात्मान श्रीरुद्ररूपम् ध्यायेत् शुद्ध स्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नाग यज्ञोप वीतिनम् व्याघ्र चर्मोत्तरीयम् च वरेण्यम् अभयप्रदम् कमण्डल् वक्षसूत्राणाम् धारिणम् शूलपाणिनम् ज्वलन्तम् पिङ्गळजटा शिखा मुद्योत धारिणम् वृष स्कन्द समारूढम् उमा देहार्थ धारिणम् अमृतेनाप्लुतम् शान्तम् दिव्य भोग समन्वितम् दिग्देवता समायुक्तम् सुरासुर नमस्कृतम् नित्यम् च शाश्वतम् शुद्धम् मक्षरमव्ययम् सर्वव्यापिनमीशानम् रुद्रम् वै विश्वरूपिणम् एवम् ध्यात्वा द्विजः सम्यक् ततो यजन मारभेत्